मित्याः हेति वसो नाम वसो नामित्याः मित्याः हेति इत्याः प्रजा प्रजा हेति इत्याः प्रजा आह प्रजा प्रजाः प्रजा वै वै प्रजाः प्रजा प्रजा वै पशवः पशवो वै प्रजा प्रजा वै पशवः प्रजेति प्रजा वै पशवः पशवो वै वै पशवो वसु वसु पशवो वै वै पशवो वसु पशवो वसु वसु पशवः पशवो वसु प्रजयाः प्रजया वसु पशवः पशवो वसु प्रजयाः वसु प्रजयाः प्रजयैव प्रजयैवैव प्रजयाः प्रजयैवैनमेनमेव प्रजयाः प्रजयैवैनम् प्रजयेति प्रजयाः देवैनमेनमेवैवैनम् पशुभिः पशुभिरेनमेवैवैनम् पशुभिः एनम् पशुभिः पशुभिरेनमेनम् पशुभिः सकम् पशुभिस्सम् पशुभिः पशुभिः समर्थयन्त्यर्थयन्तिताम् पशुभिः पशुभिः समर्थयन्ति पशुभिरिति पशुभिः समर्थयन्त्यर्थयन्ति सकम् समर्थयन्ति अर्थयन्तीत्यर्थयन्ति समहृजया सन्मया Yeah.
نعم.